वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। सर्वेभ्यः नमः। शुद्धिकौमुदी वर्गे एतदस्ति 35तमं सत्रम्। वयं पूर्वतने सत्रे 26-अधिक-100तमं पृष्ठं परिशीलयन्तः आस्म। तत्र 3 वाक्यानि परिशीलितानि। इदानीम् अन्तिमं 4थं वाक्यम् अस्ति। तिरुमलाम्बा प्रभृतीनां प्रशंसा सर्वैः क्रियते। तिरुमलाम्बा प्रभृतीना प्रशंसा सर्वैः क्रियते इत्यस्ति वाक्यम्। तिरुमलाम्बा इति संस्कृतभाषायाः प्रसिद्धा काचित् कवयित्री अस्ति। अतः तिरुमलाम्बा प्रभृतीनीनां प्रशंसा सर्वैः क्रियते। वाक्ये एव दोषः अस्ति। शुद्धं वाक्यमेव उच्चारितं मया। वाक्यमस्ति तिरुमलाम्बा प्रभृतीनीनां प्रशंसा सर्वैः क्रियते। प्रभृतीनीनाम् इति अपशब्दः, प्रभृतीनाम् इति प्रयोक्तव्यम्। सर्वदा प्रभृतीनाम् इत्येव उच्चारणं क्रियते। अत्र विशेषतया कस्यचित् मुखात् एवम् आगतम् इति कृत्वा प्रभृतीनीनाम् इति परिष्कारार्थं तद्वाक्यं लिखितमस्ति। अभ्यासवशात् शुद्धं रूपमेव उच्चारितम्। अस्तु नाम तिरुमलाम्बा प्रभृतीनीनां प्रशंसा सर्वैः क्रियते। प्रभृतीनीनां न प्रभृतीनाम् इति प्रयोक्तव्यम्। तर्हि प्रभृतिशब्दविषये किञ्चित् वयम् इदानीं जानीमः। प्रभृतिशब्दः अनव्ययम् अव्ययं च इति द्विधा अस्ति। अव्ययस्य प्रभृतिशब्दस्य आरभ्य इत्यर्थः। सोमवासरात् आरभ्य शनिवासरपर्यन्तं वर्गः प्रवर्तते। तदेव सोमवासरात् प्रभृति शनिवासरपर्यन्तम् इत्यपि वक्तुं शक्नुमः। तत्र प्रभृतिशब्दस्य आरभ्य इत्यर्थः। अद्य प्रभृति अवनताङ्गी तवास्मि दासः इति कालिदासप्रयोगः अत्र उदाहरणम्। पार्वती शिवमुद्दिश्य तपः आचरति। शिवः ब्रह्मचारिवेषेण तां परीक्षितुम् आगच्छति। अन्ते परीक्षायां पार्वती उत्तीर्णा भवति। परीक्षाम् उत्तीर्णा भवति पार्वती। तदा सः तां वदति, हे अवनताङ्गी, अद्य प्रभृति अहं तव दासः अस्मि। अत्र यः प्रभृतिशब्दः अस्ति एतत् अव्ययम्। अनव्ययस्य प्रभृतिशब्दस्य तदादयः अर्थाः, तदादयः इति अर्थः भवति। तच्च विशेषणं भवति। प्रसिद्धम् एकम् उदाहरणं झटिति स्मृतवान्। वयं सर्वेपि शारदायाः ध्यानं कुर्मः। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रान्विता या वीणावरदण्डमण्डितकरा
या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिः देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निश्चेषजाड्यापः। तत्र तु शङ्करप्रभृतिभिः देवैः इति प्रयोगः अस्ति। देवैः इति विशेषणं, तथैव शङ्करप्रभृतिः इति देवैः इति विशेष्यं, शङ्करप्रभृतिभिः इति विशेषणम् अस्ति। प्रभृतिशब्दः तत्र शब्दरूपेण अस्ति, अनव्ययरूपेण प्रयुक्तः अस्ति। षष्ठी बहुवचने तु पुंसि स्त्रियां नपुंसके च समानं रूपं प्रभृतीनाम् इति। यदि प्रभृतिः इति पुल्लिङ्गशब्दः भवति, प्रभृतिः प्रभृति प्रभृतयः, स्त्रीलिङ्गेपि तथैव रूपाणि, नपुंसकलिङ्गे चेत् प्रभृति प्रभृतिनी प्रभृतीनि इति रूपाणि भवन्ति। यथा कथमपि भवतु षष्ठी विभक्तौ तु त्रिविधानामपि प्रभृतीनाम् इत्येव षष्ठी विभक्तौ बहुवचने समानं रूपम्। नामि इति सूत्रेण दीर्घः सर्वत्रापि। अनन्तरं प्रभृतिशब्दः न इन्नन्तः, यथा गुणिन् धनिन् इत्यादि शब्दाः यथा सन्ति तथा नास्ति। तस्मात् स्त्रियां प्रभृतिनी इति रूपं प्रथमैकवचने न, षष्ठ्यां प्रभृतिनीनाम् इति रूपमपि न भवति। अतः तिरुमलाम्बा प्रभृतीनां प्रशंसा सर्वैः क्रियते इति शुद्धं वाक्यम्। अग्रिमं 27,100 पृष्ठम्। रामः पितुः आदेशं मस्तके वहन् अरण्यं गतवान्। रामेण अरण्यं गन्तव्यम् इति दशरथः उक्तवान् कैकेय्याः अपेक्षाम् अनुसृत्य। श्रीरामः पितुः आदेशं मस्तके वहन् अरण्यं गतवान्। मस्तके इति सप्तम्यन्तम् अयुक्तम्। तर्हि युक्तं किमिति चेत् मस्तकेन इति तृतीयान्तं साधु। रामः पितुः आदेशं मस्तकेन वहन् अरण्यं गतवान्। शिरस् शब्दः यदि स्वीक्रियते, पितुः आदेशं शिरसि वहन् अरण्यं गतवान् इति न वक्तव्यम्। पितुः आदेशं शिरसा वहन् अरण्यं गतवान् इति तृतीयान्तं रूपं प्रयोक्तव्यम्। यानस्य करणत्वं भवति संस्कृते। लोकयानेन गच्छति, वाहनेन गच्छति इत्यादीनि उदाहरणानि वयं स्मरामः एव। एतद्विषये चारुदेवशास्त्रिणः वदन्ति, न केवलं मुख्यं यानम् अपि तु उपचरितयानभावाः अपि भावाः करणत्वेन व्यवह्रियन्ते, न च व्यभिचारं सहन्ते। अन्यानि अपि यानि भवन्ति, किं तत्र अमुख्यानि अपि, तानि अपि करणत्वमेव वहन्ति, व्यभिचारं न सहन्ते। इत्युक्ते एतद् करणं न अधिकरणं भवितुमर्हति इत्यादि व्यभिचारं ते न सहन्ते। स्कन्धेन भारं वहति इत्यत्र स्कन्धे यानत्वाध्यारोपेण करणत्वमेव अभिप्रयन्ति। यद्यपि स्कन्धेन वहति इत्यत्र कथम् इति प्रश्नः भवति। स्कन्धस्यापि यानत्वम्
अध्यारोप्यते। अध्यारोपणेन तस्यापि स्कन्धस्यापि करणत्वं सिद्धं भवति, न कदाचित् अधिकरणत्वम्। तेन स्कन्धे भारं वहति इति अपप्रयोगः इति। स्कन्धे भारं वहति, स्कन्धस्य अधिकरणत्वमेव कल्पयित्वा सप्तमी विभक्तिः प्रयुज्यते चेत् दोषः। स्कन्धशब्दस्य तृतीया विभक्तिः वक्तव्या, स्कन्धेन भारं वहति। एवं प्रयोगः एव श्रेयसे इति चारुदेवशास्त्रिणः अपि लिखन्ति। प्राचीनाः प्रयोगाः बहवः सन्ति। स्कन्धादिशब्दानां करणत्वमेव यत्र अस्ति तादृशाः बहवः प्राचीनाः प्रयोगाः अपि दृश्यन्ते। यथा वह्येदमित्रं स्कन्धेन इति पञ्चतन्त्रे अस्ति। पाठान्तरं भवति, भिन्नभिन्नपाठाः भवितुमर्हन्ति। प्रधाने पाठे तु पञ्चतन्त्रे एवमस्ति। काकोलूकीयम् इत्यस्मिन् तन्त्रे एषः श्लोकः अस्ति। स्कन्धेनापि वह्येच्छत्रुं कालमासाद्य बुद्धिमान् वहता कृष्णसर्पेण मण्डूका विनिपातिताः। मण्डूक मन्दविषसर्पकथा इति एका कथा अस्ति काकोलूकीये। तस्याः कथायाः आरम्भात् पूर्वम् एषः श्लोकः अस्ति। बुद्धिमान् जनः यः अस्ति तेन स्कन्धेनापि शत्रुः वोढव्यः भवति। स्कन्धेनापि वहेत् शत्रुं कालमासाद्य बुद्धिमान्। तत्र स्कन्धेन वहति इति प्रयोगः अस्ति। पुनः हर्षचरितस्य प्रयोगः। हर्षचरितं तु गद्यमस्ति। तत्र अस्ति हारमुरसा दधानम्। कश्चन जनः आगतः, तं जनम् एषः पश्यति। सः हारम् उरसा दधानः अस्ति। मालां हारं सः उरसा वक्षसा सः दधानः अस्ति। हारमुरसा दधानम्। तथैव हर्षचरितस्यैव अन्योपि प्रयोगः दर्शितः अस्ति। मौलिना पाण्डुरम् उष्णीशम् उद्वहता इत्यादि। पाण्डुरम् उष्णीशं मौलिना उद्वहति। मौलौ उद्वहति इति प्रयोगः नास्ति, मौलिना उद्वहति तृतीया विभक्तिः प्रयुक्ता अस्ति। पुनः गामधास्यत् कथं नागः मृणालमृदुभिः फणैः इति कुमारसम्भवस्य प्रयोगः कालिदासेन कृतः अस्ति। तथैव अंकेनादाय वैदेहीं पपात भुवि रावणः इति वाल्मीकिरामायणे प्रयोगः अस्ति। एवं प्राचीनकाव्येषु सर्वत्रापि एतादृशप्रसङ्गे तृतीया विभक्तिः एव प्रयुक्ता अस्ति, न तु सप्तमी। एतेषु उदाहरणेषु ये तृतीयान्ताः ते वस्तुतः अधिकरणभूताः एव। अर्थस्थो अधिकरणस्य अर्थः एव, तथापि करणत्वविवक्षा तस्मात् तृतीया च। विवक्षातः कारकाणि भवन्ति इति वदन्ति खलु। वक्तुः विवक्षा कथमस्ति? तृतीया एव विवक्षिता अस्ति, अतः अत्र तृतीया। विषयेऽस्मिन् चारुदेवशास्त्रिणां वाक्यम् इत्थं। ग्रन्थकारस्य चारुदेवशास्त्रिणां विषये महती श्रद्धा। इत्युक्ते एतादृशेषु विषयेषु वाक्यप्रयोगादिविषयेषु महत् चिन्तनं कृतवन्तः ते एव पूर्वतनकाले। अतः तेषां विषये अत्यन्तं गौरवबुद्ध्या ग्रन्थकारः मध्ये मध्ये
तेषां वाक्यानि उदाहरति। अत्र उदाहरणेषु गतिर्वा प्रापणं वा न अर्थः। एतेषु सर्वेषु उदाहरणेषु गतिः प्रापणम् इति वा न अर्थः। येन करणस्य अवकाशः भवेत्। धारणमेव तु सर्वत्र अभिप्रेयते। एतेषु सर्वेषु धारणम् इति अर्थः एव वस्तुतः तेन अधिकरणत्वं प्राप्नोति। करणं चेह नितान्तम् असत्, अधिकरणं च परमार्थसत्, तथापि करणत्वमेव विवक्षन्ति शिष्टाः। एवमस्ति चेदपि शिष्टाः अत्र करणत्वमेव इच्छन्ति, तदेव वक्तुमिच्छन्ति। तस्मात् कारणात् करणे तृतीया इति सर्वत्रापि तृतीया विभक्तेः प्रयोगः कृतः अस्ति। तस्मात् मस्तकेन वहन् इति तृतीयान्तमेव युक्तम्। एषा स्पष्टा धारणा अस्ति। अतः स्कन्धेन स्यूतं नयति, शिरसा भारं वहति, एवं तृतीयान्तस्य प्रयोगः एव उचितः। 28,100 पृष्ठम्, अग्रिमं पृष्ठम्। संधिः समासः इत्यादीनाम् अर्थः अध्यापकेन बोधितः। यत्र दोषः अस्ति अथवा दोषसंभावना अस्ति तत् पदं स्थूलाक्षरैः मुद्रितं भवति। अत्र मुद्रितमस्ति संधिः समासः इत्यादीनाम् अर्थः अध्यापकेन बोधितः। इत्यादीनां स्थूलाक्षरैः मुद्रितम् अस्ति इदं पदम्। इत्यादीनाम् इति अपशब्दः। इत्यादीनाम् इति प्रयोक्तव्यम्। इत्यादि शब्दः इकारान्तः। स्वरान्तानां षष्ठी बहुवचने नामि इति सूत्रेण दीर्घः एव। अतः इत्यादीनाम् इति रूपम्। इत्यादीनाम् इति रूपम्। दकारोत्तरं दीर्घः ईकारः। हलन्त शब्दानां तु षष्ठी बहुवचने दीर्घस्य प्रसक्तिः नास्ति। विद्यार्थी अस्ति, षष्ठी बहुवचनं विद्यार्थिनाम्। एवमेव गुणिनां, धनिनां, तत्र सर्वत्र षष्ठी बहुवचने इकारस्य ह्रस्वत्वं, दीर्घत्वं नास्ति। किन्तु अजन्ताः शब्दाः भवन्ति चेत् नामि इति सूत्रेण दीर्घः भवति। वस्तूनां, तत्रापि केषाञ्चित् भ्रमः भवति। वस्तूनाम् इति वदन्ति, न, वस्तुनः, वस्तुनोः, वस्तूनां दीर्घस्य प्रयोगः करणीयः। अग्रिमं वाक्यं। मया अरण्ये व्याघ्रः चक्षुभ्यां दृष्टः। चक्षुभ्यां दृष्टः। चक्षुभ्याम् इति अपशब्दः। चक्षुर्भ्यां रेफसहितं चक्षुर्भ्याम् इति प्रयोक्तव्यम्। किमर्थम् इति चेत् चक्षुष् शब्दः सकारान्तः। चक्षुस् वस्तुतः चक्षुस् इति शब्दः, प्रातिपदिकं तु चक्षुस् इति भवति। अतः चक्षुष् शब्दः सकारान्तः। द्वितीया द्विवचने चक्षुष्भ्याम् इति स्थिते हश् परत्वात् सकारस्य ऋत्वं भवति। ऋत्वे सति चक्षुर्भ्याम् इति रूपम्। रेफस्य लोभस्य प्रसक्तिः तु नास्ति। येन
चक्षुभ्याम इति रेफसहितं रूपं प्राप्येत। अस्माकं संशयस्य कारणम् एतदेव। प्रायः अन्येषु सर्वेषु शब्देषु बहुत्र प्रातिपदिकं यदस्ति अनन्तरं भ्याम् इति वदामः तावदेव, कुत्रचित् दीर्घः भवति, अन्यथा तु तावदेव अस्ति। तस्मात् कारणात् चक्षुभ्याम् इति वदन्ति केचन, तथा न। अत्र तु सकारः तस्य रेफः भवति, चक्षुर्भ्याम् इति रूपं भवति। अग्रिमं वाक्यं, शाकुन्तलम् इंग्लिश, जर्मन इत्यादि भाषया अनूदितम् अस्ति। कालिदासस्य नाटकम् अभिज्ञानशाकुन्तलं, कदाचित् शाकुन्तलम् इति किम् एकदेशस्य प्रयोगः क्रियते, शाकुन्तलं नाटकम् इति। अतः शाकुन्तलम् इंग्लिश, जर्मन इत्यादि भाषया अनूदितम् अस्ति। इत्यादि भाषया इति एकवचनान्तप्रयोगः दुष्यति। इत्यादि भाषया इति, इत्यादिभिः भाषाभिः इति बहुवचनान्तप्रयोगः करणीयः। यद्यपि तत्र समासः कृतः अस्ति इत्यादि भाषया इति, तथा कथनमपि न तथा उचितम्। असमस्तं प्रयोगम् इच्छति ग्रन्थकारः। सः वदति इत्यादिभिः भाषाभिः इति बहुवचनान्तप्रयोगः एव वरम्। तदा किं वक्तव्यं? शाकुन्तलम् इंग्लिश, जर्मन इत्यादिभिः भाषाभिः अनूदितं वर्तते, तथा वक्तव्यम्। इंग्लिश प्रभृतयः भाषाः सन्ति बह्व्यः। इत्यादि शब्देन ताः सर्वाः संगृह्यन्ते। तस्मात् इत्यादि शब्दोत्तरं भाषाभिः इति तृतीया बहुवचनान्तं युक्तम्। अतः इत्यादिभिः भाषाभिः इति बहुवचनान्तप्रयोगः एव साधुः। इत्यादि भाषया इति एकवचनान्तप्रयोगः न करणीयः। तथैव तत्र विग्रहवाक्यरूपेण इंग्लिश, जर्मन इत्यादिभिः भाषाभिः अनूदितम् अस्ति इति प्रयोगं कुर्मः चेदेव उत्तमम् इति ग्रन्थकारस्य आशयः। अग्रिमं वाक्यं परिशीलयाम तावत्। कर्णाटाङ्ग्लसंस्कृतभाषया वा उत्तरं लिखत। परीक्षायां कदाचित् प्रश्नपत्रे एतद् वाक्यम् आसीत्। यः प्रश्नदाता अस्ति सः चिन्तयति छात्राणां कष्टं न भवेत्, अतः सः कर्णाटकभाषया वा लिखतु, आङ्ग्लभाषया वा लिखतु, संस्कृतभाषया वा लिखतु इति अपेक्षा अस्ति तस्य। तदर्थं सूचना एवं दत्ता अस्ति, कर्णाटकाङ्ग्लसंस्कृतभाषया वा उत्तरं लिखत। कर्णाटकभाषया, आङ्ग्लभाषया, संस्कृतभाषया वा इति वक्तुम् इच्छते वक्ता, तेन समासः कृतः अस्ति। कर्णाटाङ्ग्लसंस्कृतभाषया इति कर्णाटकञ्च आङ्ग्लञ्च संस्कृतञ्च कर्णाटकाङ्ग्लसंस्कृतानि इति द्वन्द्वसमासः। द्वन्द्वान्ते श्रूयमाणं पदं प्रत्येकम् अभिसम्बध्यते। भाषा इति शब्दः अत्र अस्ति, अतः तस्मात् कर्णाटकभाषा, आङ्ग्लभाषा,
संस्कृतभाषा च इति समुच्चयस्य भानं भवति। समस्तात् पदात् बहिः वा शब्दं निवेश्य कर्णाटकांग्ल संस्कृत भाषया वा इति समस्तपदात् बहिः वा शब्दं निवेश्य वक्ता इच्छति यत् तस्य अन्वयः समासगतेन एकैकेन अपि शब्देन भवतु इति। वा शब्दं तु सः समस्तपदात् बहिः प्रयुक्तवान् अस्ति। तस्य पदस्य प्रत्येकं शब्देन सह अन्वयः भवतु इति सः इच्छति। किन्तु वा शब्दस्य तादृशं सामर्थ्यं नास्ति। तस्मात् अत्र समासः न उचितः। कर्णाटकभाषया, आङ्ग्लभाषया, संस्कृतभाषया वा इति व्यस्तः एव प्रयोगः साधुः अत्र। समस्तः प्रयोगः दोषाय, व्यस्तः प्रयोगः एव साधुः। भाषायाम् अनुवदत इति सप्तम्यन्त प्रयोगः अनुचितः इति तो पूर्वम् उक्तमेव। संस्कृतभाषायाम् अनुवदत इति न वक्तव्यम्। संस्कृतभाषया अनुवदत इति तृतीयान्तं रूपं प्रयोक्तव्यम् इति पूर्वमपि उक्तम् अस्त्येव। स्मारणं केवलम्। अग्रिमं वाक्यम्। अध्यापकः विद्यार्थिन्यः आहूतवान्। विद्यार्थिन्यः इति प्रथमान्तम् अस्थाने, विद्यार्थिनीः इति द्विवचनान्तं रूपं प्रयोक्तव्यम्। अहं चिन्तयामि प्रायः एतस्य दोषस्य कर्तारः द्विवचनान्तं प्रयोक्तव्यम् इति न जानन्ति इति न, ते जानन्ति। अनवधानात् प्रथमाविभक्तिरूपमेव प्रयुज्यते। कदाचित् भ्रमवशात् आकारान्तशब्दान् स्मरामः। रमा रमे रमाः, रमां रमे रमाः। प्रथमाविभक्तौ बहुवचनेपि रमाः, द्वितीयाविभक्तौ बहुवचनेपि रमाः इत्येव। सर्वा शब्दः, सर्वा सर्वे सर्वाः, सर्वां सर्वे सर्वाः, उभयत्रापि सर्वाः सर्वाः इत्येव। बालिका शब्दः, बालिका बालिके बालिकाः, बालिकां बालिके बालिकाः, बालिकाः बालिकाः उभयत्रापि। बहुत्र प्रथमाविभक्तौ द्वितीयाविभक्तौ च रूपं समानं भवति। तस्मात् कारणात् कदाचित् भ्रमः भवति, कदाचित् अनवधानं भवति। तदर्थं द्वितीयाविभक्तेः बहुवचनरूपम् अन्येषु शब्देषु आकारान्तशब्देषु यथा अस्ति तथैव विद्यार्थिन्यः प्रथमाविभक्तौ अस्ति, विद्यार्थिन्यः इति द्वितीयाविभक्तौ अपि तथैव प्रयुज्यते अनवधानवशात्। अतः विद्यार्थिनी शब्दः अत्र कर्म, कर्मणः द्वितीया। विद्यार्थिन्यः इति तु प्रथमा बहुवचनान्तं रूपम्। विद्यार्थिनी शब्दस्य द्वितीया बहुवचनान्तं रूपं विद्यार्थिनीः इति। तस्मात् तदेव रूपम् अत्र प्रयोक्तव्यम्। प्रथमा बहुवचनान्त द्वितीया बहुवचनान्त रूपयोः भेदस्य अज्ञानात् कदाचित् एतादृशाः प्रयोगाः क्रियन्ते। बहूनां छात्राणां तथैव कार्यकर्तॄणां मुखात् एतादृशः प्रयोगः श्रूयते। द्वितीयाविभक्तिरूपं वक्तव्यं, प्रथमाविभक्तिरूपमेव प्रयुज्यते। एतादृशाः प्रयोगाः श्रूयन्ते। अन्यानि उदाहरणानि यथा, अन्यानि अपि कानिचित् उदाहरणानि दर्शितानि सन्ति। प्रथमम् अशुद्धम् उच्यते। सः लेखन्यः क्रीतवान्। लेखनी इति ईकारान्त स्त्रीलिङ्गशब्दः।
सः लेखन्यः क्रीतवान्। शुद्धं रूपं भवति सः लेखनीः क्रीतवान्। सा अङ्कन्यः दत्तवती, अङ्कन्यः दत्तवती। अङ्कन्यः इति प्रथमविभक्तौ। सा अङ्कनीः दत्तवती, अङ्कनीः इति द्वितीयविभक्तौ बहुवचनरूपम्। बालः भगिन्यः सूचितवान्, अशुद्धं रूपं। बालः भगिनीः सूचितवान्, भगिनीः सूचितवान्। ईकारान्तशब्देषु केवलं भ्रमः इति नास्ति। रामः मातरः नमस्कृतवान्। मातृशब्दः, ऋकारान्तः मातृशब्दः अस्ति। रामः मातरः नमस्कृतवान्, किन्तु द्वितीयविभक्तौ बहुवचनरूपं भवति मातृः। रामः मातृः नमस्कृतवान्। मातरं मातरौ मातृः, रामः मातृः नमस्कृतवान्। अध्यापकः चत्वारः बालिकाः बोधितवान्। अध्यापकः चत्वारः बालिकाः बोधितवान्। पुनः चत्वारः बालिकाः इत्यत्र बालिकाः इति स्त्रीलिङ्गशब्दः, तच्चतुर्शब्दस्यापि स्त्रीलिङ्गरूपं प्रयोक्तव्यं। चतस्रः बालिकाः इति भवेत्। अध्यापकः चतस्रः बालिकाः बोधितवान्। चतस्रः इति यः शब्दः अस्ति प्रथमाविभक्तौ अपि चतस्रः इत्येव, द्वितीयाविभक्तौ अपि चतस्रः इत्येव। अत्र चतस्रः इति न भवति। अतः शुद्धं रूपम् अध्यापकः चतस्रः बालिकाः बोधितवान्। तिस्रः, त्रिशब्दः अपि स्त्रीलिङ्गे, तिस्रः तिस्रः इत्येव। तत्र पुनः तिस्रः इति न भवति। यथा मातृः अस्ति तद्वद् तिस्रः चतस्रः इति न भवति। तिस्रः चतस्रः इत्येव। अध्यापकः चतस्रः बालिकाः बोधितवान्। विशेषतया एतानि दोषस्थानानि सन्ति। ईकारान्तस्त्रीलिङ्गशब्दाः तथैव ऋकारान्तस्त्रीलिङ्गशब्दाः तेषां द्वितीयाविभक्ति बहुवचनरूपेषु सामान्यतः वयं प्रमादं कुर्मः। किञ्चित् जागरूकता ओढव्या। अग्रिमं वाक्यमस्ति। अहं धर्मश्रीं पठितवान्। धर्मश्रीः इति कन्नडभाषायां सुप्रसिद्धः कश्चन उपन्यासग्रन्थः। एस्.एल्. भैरप्प महोदयः अस्ति। सः कन्नडभाषया धर्मश्री नामकम् उपन्यासं रचितवान्। तस्य संस्कृतेन अनुवादः कृतः अस्ति। अनूदितस्य ग्रन्थस्य अपि नाम अस्ति धर्मश्रीः इत्येव, विसर्गः अस्ति एक्स्ट्रा, तावदेव। तम् उपन्यासं कश्चन पठितवान्। सः वदति अहं धर्मश्रीं पठितवान् इति। धर्मश्रियम् इति प्रयोगः साधुः। धर्मश्रियं पठितवान् इति प्रयोगः साधुः। धर्मश्रीः इति कश्चन कथाग्रन्थः, उपन्यासः इति मया उक्तमस्ति, कश्चन कथाग्रन्थः। श्रीशब्दात् द्वितीयैकवचने श्रियम् इति रूपम्, तस्मात् धर्मश्रियम् इति प्रयोक्तव्यम्। अहं धर्मश्रियं पठितवान् इति प्रयोगः करणीयः। धर्मश्री इति किञ्चन अव्युत्पन्नं नाम इति यदि प्रयोक्तुः आशयः तर्हि धर्मश्रीम् इत्येतदपि समर्थनार्हं स्यात्। केचन वदन्ति यस्य कस्यचित् नाम अस्ति तस्य नाम्नः व्युत्पत्तिः इत्यादिकं किमपि न चिन्त्यते, अव्युत्पन्नं किञ्चन पदं,
संज्ञारूपेण तद्नाम कृतमस्ति। तस्य विभक्तियोजनं तु कर्तुं शक्यमिति पूर्वमपि चिन्तितमस्ति। अतः धर्मश्री इति काचित् संज्ञा किमपि एकं नाम। अतः धर्मश्रीम् इत्येव वदामि इति वदति चेत् तदपि समर्थनार्हम् अस्ति। किन्तु धर्मपदं श्रीपदञ्च संस्कृतं समासवृत्त्या तयोः योगः। धर्मस्य श्रीः इति वा वदतु कथमपि समासवृत्त्या तयोः पदयोः योगः। धर्मश्री पदस्य व्युत्पन्नत्वकथने एव औचित्यम्। यत्र शब्दद्वयमपि संस्कृतमेव अस्ति, व्युत्पत्तिप्रदर्शनेपि क्लेशः नास्ति, तत्रापि पुनः एतद् अव्युत्पन्नं पदम् इति किमर्थं वक्तव्यम् इति ग्रन्थकारस्य प्रश्नः। संज्ञापदानां केषाञ्चित् अव्युत्पन्नत्वं क्वचित् अङ्गीक्रियते। एतादृशं किञ्चन नाम अस्ति, संज्ञारूपेण क्रियते तद्नाम, तत्र व्युत्पत्तिप्रदर्शनं न क्रियते, अव्युत्पन्नं पदम् इत्येव स्वीक्रियते। एवमपि अस्ति कुत्रचित्। यथा सविता, प्रसिद्धः एषः शब्दः अस्ति, सविता इति शब्दः। कन्याकुमारीतः हिमालयपर्यन्तं सर्वेषु राज्येषु एतादृश्यः सविताः भवन्ति। बालिकानां सविता इति नामकरणं क्रियते, तद्बहुवचनमुक्तान् सविताः इति। अतः एतेन पदेन काचित् बालिका निर्दिश्यते, सविता नाम्नी काचित् बालिका निर्दिश्यते। यदि अत्र प्रकृतिप्रत्ययादिकं चिन्त्यते तर्हि अस्य पदस्य ऋकारान्तता पुंस्त्वञ्च आपद्येत। तत्र धातुः कः, प्रत्ययः कः इत्यादि चिन्तनं यदि क्रियते शक्यते एव। चिन्तनं क्रियते चेत् एषः शब्दः ऋकारान्तः सवितृशब्दः, पुल्लिङ्गशब्दः, सूर्यः इत्यर्थः तस्य, सविता इत्यस्य। अतः तादृशः अर्थः सिद्ध्यति। तेन व्यवहारः दुःशकः स्यात्। प्रकृतिप्रत्ययविवेकं कृत्वा सवितृशब्दः यः अस्ति पुल्लिङ्गवाचकः, तं शब्दं स्वीकृत्य एतस्याः बालिकायाः तद्नाम इति वदामश्चेत् व्यवहारे अस्माकं क्लेशः भवति। पुनः सविता गतवान् इति वक्तव्यं वा, सविता गतवती इति वक्तव्यं वा, एवं बहवः क्लेशाः आपद्यन्ते। तेन व्यवहारः दुःशकः स्यात्। तस्मात् अत्र सविता इति आकारान्तः कश्चन अव्युत्पन्नः शब्दः इति उच्यते। सविता इत्यस्ति, एषः आकारान्तः कश्चन अव्युत्पन्नः शब्दः। अगतिकगत्या कथनम् एतत्। एवं किमर्थं वक्तव्यं भवति इति चेत् अन्या गतिः नास्ति। पुल्लिङ्गसवितृशब्देन बालिकायाः बोधः भवति इति वक्तुं बहु कष्टं भवति। अतः सविता इति किं वदामः, अव्युत्पन्नं किञ्चन पदम् इति स्वीकुर्मः। बहुत्र एवं स्वीकरणीयं भवति, अन्या गतिः नास्ति। एतेन न्यायेन धर्मश्री शब्दविषये यदा विवेचनं क्रियते तत्र तु तावान् क्लेशः नास्ति। धर्मश्रियम् इति कथनं सुकरं, बहु क्लेशोऽपि नास्ति। यदि तत्रापि क्लेशम् अनुभवन्ति तर्हि धर्मश्रीं पठितवान् इति कथयन्तु नाम। किन्तु अधिकक्लेशं विना धर्मश्रियं पठितवान् इति निर्वाहः कर्तुं शक्यते। तथैव करणम् उत्तमम्। अग्रिमं वाक्यम्। उदुपसर्गपूर्वकस्य तरणार्थकस्य तृ धातोः
क्तप्रत्यये तीर्णः इति रूपम्। किं वदति ग्रन्थकारः इति न ज्ञायते। प्रथमम्, उत् उपसर्गपूर्वकस्य तरणार्थकस्य तृ धातोः क्तप्रत्यये तीर्णः इति रूपम्। उत् उपसर्गपूर्वकात् तरणार्थकात् तृ धातोः क्तप्रत्यये तीर्णः इति रूपम् इति वक्तव्यम्। उदुपसर्गपूर्वकात् तरणार्थकात् इति पंचम्यन्तं रूपमेव प्रयोक्तव्यम्। प्रथमवाक्ये उदुपसर्गपूर्वकस्य तरणार्थकस्य तृ धातोः इत्युक्तमस्ति। द्वितीये वाक्ये उदुपसर्गपूर्वकात् तरणार्थकात् तृ धातोः इति प्रयोगः कृतः अस्ति। द्वितीयं यदस्ति पंचम्यन्तप्रयोगः यत्र कृतः अस्ति तद्वाक्यं साधु। किमर्थम् इति चेत् प्रत्ययः यस्मात् विधीयते तस्मात् पंचमी स्यात् न तु षष्ठी। प्रत्ययस्य विधानं यदा क्रियते तदा यस्मात् प्रत्ययः क्रियते तस्य पंचमी विभक्तिः भवति। प्रत्ययः यस्मात् विधीयते तस्मात् पंचमी स्यात् न तु षष्ठी। प्रत्ययः सदापि परः एव भवति। यदा षष्ठी प्रयुज्यते तदा षष्ठ्यन्तस्य स्थाने इत्यर्थः सिद्ध्यति। तस्मात् धातोः स्थाने एव प्रत्ययः स्यात्। षष्ठी यदि उच्यते तन्नाम धातुम् अपनीय प्रत्ययः तिष्ठेत्। धातोः स्थाने इत्युच्यते चेत् धातुम् इतः निष्कास्य प्रत्ययः आगत्य तिष्ठेत्। तथा न वक्तव्यम्। स च आशयः अत्र न अभिप्रेतः। धातोः अनन्तरं धातोः परम् इति वक्तव्यम्। अतः पंचमी एव प्रयोक्तव्या। अतः षष्ठ्यन्तस्य प्रयोगः अनुचितः। पंचम्यन्तानि एव पदानि प्रयोक्तव्यानि। तदा एतद्वाक्यं कथं भवति? उदुपसर्गपूर्वकात् तरणार्थकात् तृ धातोः इति क्तप्रत्यये कृते तीर्णः इति रूपं सिद्धं भवति। अग्रे वाक्यं वक्तुं शक्यते। अन्यानि कानिचित् उदाहरणानि। अतः तस्य द्वितीया। अनवधानवशात् अस्माभिः सर्वैः अपि एषः दोषः क्रियते एव। धातुः अस्ति, अनन्तरम् अत्र शब्दः अस्ति, तस्य शब्दस्य द्वितीया विभक्तिः इत्यादि वदामः वयम्। अतः तस्य द्वितीया इति न वक्तव्यम्। अतः तस्मात् द्वितीया। तत् शब्दस्य पंचमी एकवचनं रूपम्। अतः तस्मात् द्वितीया। तस्य तव्यत् प्रत्ययः कर्मार्थे। पठितव्यम् इत्यस्ति। कथं रूपं सिद्धम् अभवत् इति चेत् पठ धातुः अस्ति, तव्यप्रत्ययः अथवा तव्यत् प्रत्ययः इति वदामः। कस्य? पठ धातोः तव्यत् प्रत्ययः कर्मार्थे अस्ति इति वयं वदामः। पठ धातोः इति समीचीनं। षष्ठ्यामपि पंचम्यां तु समानं रूपम् अस्ति, किन्तु तस्य इति न वक्तव्यं। तस्मात् तव्यत् प्रत्ययः कर्मार्थे। पठ इति धातुः, तस्मात् तव्यत् प्रत्ययः कर्मार्थे। तस्मात् इति पंचमी वक्तव्या। यत् प्रत्ययः अजन्तस्य विहितः। अजन्तशब्दाः ये सन्ति तेषां शब्दानां यत् प्रत्ययः विहितः अस्ति इति वदामः। किन्तु यत् प्रत्ययः अजन्तात् विहितः। अजन्तात् शब्दात्
यत् प्रत्ययः विहितः अस्ति। अग्रिमम् उदाहरणं तस्य चतुर्थी विहिता। रामाय नमः, कृष्णाय नमः इत्यादि वदामः। नमः शब्दस्य प्रयोगः अस्ति, पूर्वं यः शब्दः अस्ति तस्य शब्दस्य चतुर्थी विभक्तिः विहिता इति उच्यते। अतः तस्मात् चतुर्थी विहिता इति अत्रापि पंचमी विभक्तेः प्रयोगः करणीयः। एवम् अत्र सर्वत्र एवं दोषः संभवति इत्यस्य कारणं तु विशिष्य अस्माकं मातृभाषा, मातृभाषा प्रभावकारणतः एतादृशाः दोषाः संभवन्ति इति विशिष्य यत्र प्रत्ययाः विधीयन्ते तत्र सर्वत्रापि तस्मात् इति पंचमी विभक्तेः एव प्रयोगः करणीयः। एतावता अद्यतनं पाठनं समापयामि। नमो नमः।